गुरुवार को भगवान विष्णु की कृपा पाने को करें ये इस स्तोत्र का पाठ, चमक जाएगी किस्मत। विष्णु सहस्रनाम। गुरुवार को भगवान विष्णु की कृपा पाने को करें ये इस स्तोत्र का पाठ, चमक जाएगी किस्मत। एबीपी लाइव अपडेटेड एट 27 सितंबर 2023 रात के 8:21 IST। विष्णु सहस्रनाम स्तोत्र। गुरुवार का दिन विष्णु जी की पूजा के लिए खास होता है। इस दिन अगर आप श्री विष्णु सहस्रनाम स्तोत्र का पाठ करेंगे तो आपके सभी बिगड़े काम बनने लगेंगे। विष्णु सहस्रनाम। गुरुवार को भगवान विष्णु की कृपा पाने को करें ये इस स्तोत्र का पाठ, चमक जाएगी किस्मत। विष्णु सहस्रनाम पाठ। NEXTTREV। विष्णु सहस्रनाम स्तोत्र। गुरुवार का दिन विष्णु पूजा के लिए सर्वश्रेष्ठ माना गया है। इस दिन विष्णु सहस्रनाम स्तोत्रम का पाठ करना बहुत फलदायी होता है। विष्णु सहस्रनाम स्तोत्र का उल्लेख महाभारत के अनुशासन पर्व में हुआ है। जब भीष्म पितामह मृत्युशैया पर थे तब उन्होंने युधिष्ठिर को भगवान विष्णु के दिव्य 1000 नामों से युक्त इस कल्याणकारी स्तोत्र का उपदेश किया था। आइए जानते हैं विष्णु सहस्रनाम का पाठ। श्री परमात्मने नमः। अथ श्री विष्णु सहस्रनाम स्तोत्रम। यस्य स्मरण मात्रेण जन्म संसार बंधनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशंपायन उवाच। श्रुत्वा धर्मांशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तन्वं पुनरेवाभ्यभाषत। एक। युधिष्ठिर उवाच। किमेकं दैवतः लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभं दो। को धर्मः सर्वधर्माणां भवतः परमो मतः कि जपन मुच्यते जंतुर्जन्म संसार बंधनात्। तीन। भीष्म उवाच। जगत प्रभु देवदेव मनंतं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सत्तोत्थितः चार। तमेव चार्चयन् नित्य भक्त्या पुरुषं व्ययम् ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च पांच। अनादिनिधनं विष्णु सर्वलोक महेश्वरम् लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेच्छय। ब्राह्मण्य सर्वधर्मज्ञ लोकाना कीर्तिवर्धनम् लोकनाथ महद्भूतं सर्वभूत भवोद्भवम्। सात। एष मे सर्वधर्माणा धर्मोधिक्तमो मतः यद्भक्त्या पुंडरीकाक्षं स्तवैरर्चेन्नरः सदा। आठ। परम यो महत्तेजः परम यो महत्तपः परम यो महद्ब्रह्म परम यः परायणं न पवित्राणा पवित्रं यो मंगलाना च मंगलम् दैवतं देवताना च भूताना यो व्ययः पिता। दस। यतः सर्वाणि भूतानि भवन्त्यादियुगाग्मे यस्मिश्च प्रलयं यान्ति पुनरेव युगक्षे। ग्यारह। तस्य लोक प्रधानस्य जगन्नाथस्य भूक्ते विष्णोर्नाम सहस्रण में श्रेणु पाप भयापहं। बारह। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभ्यः परिगीतानि तानि वक्ष्यामि भूते। तेरह। विश्वण विष्णुर्वषट्कारो भूत भव्य भवत्प्रभुः भूतकृत भूतभृत भावो भूतात्मा भूत भावनः। चौदह। पूतात्मा परमात्मा च मुक्ताना परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोक्षर एव च। पंद्रह। योगो योगविदा नेता प्रधान पुरुषेश्वरः नारसिंहः पुः श्रीमान केशवः पुरुषोत्तमः। सोलह। सर्वः शर्वः शिवः स्थाणुर्भूतादिर्निधिर्व्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। सत्रह। स्वयंभूः शंभुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः। अठारह। अप्रमेयो हृषिकेशः पद्मनाभोमर प्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थविरो ध्रुवः। उन्नीस। अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिक्कुब्धां पवित्रं मंगलम परम। बीस। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। इक्कीस। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। बाईस।
सुरेशः शरणः शर्म विश्वरेताः प्रजाभवः। अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः 23। अजः सर्वेश्वरः सिद्धः सिद्धियः सर्वादिरच्युतः। वृषाक्तिर्मे आत्मा सर्वयोगविनिहसृतः 24। वसुर्वसुम्नाः सत्यः समात्मा संमितः समः। अमोघः पुंडरीकाक्षो वृषकर्मा वृषाकृतियः 25। रुद्रो बहुशिरा बभुर्विश्वयोनिः शुचिश्रवाः। अमृतः शाश्वतः स्थाणुर्वरारोहो महात्पाः 26। सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यंगो वेदांगो वेदविद कविः 27। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्बुध 28। भ्राजिष्णुर्भोजनम भोक्ता सहिष्णुर्जगदादिजय। अंघो विजयो जेता विश्वयोनिः पुनर्वसुः 29। उपेन्द्रो वामनः प्रांशुर्मोघः शुचिरुर्जितः। अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः 30। वेद्यो वैद्यः सदायोगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः 31। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतियः। अनिर्देशवपुः श्रीमान मे आत्मा महादृधृक् 32। महेशवासो महीभर्ता श्रीनिवासः सतागतियः। अनिरुद्धः सुरानंदो गोविंदो गोविदापतियः 33। मरीचिर्दम्नो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुत्पाः पद्मनाभः प्रजापतियः 34। अमृत्युः सर्वदृक् सिंहः संधाता संधिमान स्थिरः। अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहा 35। गुरुर्गुरुत्मो धाम सत्यः सत्यपराक्रमः। निमिषो निमिषः स्रग्वी वाचस्पतिरुदार्धियः 36। अग्रणीर्ग्रामनीयः श्रीमान न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात 37। आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः। अह संवर्तको वहनिर्निलो धरणीधरः 38। सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग् विभुः। सत्कर्ता सत्कृतः साधु झनुर्नारायणो नरः 39। असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृत शुचियः। सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः 40। वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः 41। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुरः। नैक्रूपो बृहद रूपः शिपिविष्टः प्रकाशनः 42। ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः। ऋद्धः स्पष्टाक्षरो मंत्रश्चंद्रांशुर्भास्करद्युतिः 43। अमृतांशूद्भवो भानुः शशबिन्दुः सुरेश्वरः। औषधं जगतः सेतुः सत्यधर्म पराक्रमः 44। भूतभव्य भवन्नाथः पवनः पावनोनलः। कामः कामकृत कांतः कामः कामप्रदः प्रभुः 45। युगादिकृद्युगावर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजिदन्तजित् 46। ष्टो विशिष्टः शिष्टेष्टः शिखंडी नहुषो वृषः। क्रोधा क्रोधकृत्कर्ता विश्वबाहुर्महीधरः 47। अच्युतः प्रथितः प्राणः प्रान्दो वासवानुजः। अपानिधिर्धिष्ठानं प्रमत्तः प्रतिष्ठितः 48। स्कंदः स्कंदधरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुरादिदेवः पुरंदरः 49। अशोकस्तारण स्तारः शूरः शौरिर्जनेश्वरः। अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः 50। पद्मनाभोर्विन्दाक्षः पद्मगर्भः शरीरभृत्। महर्धिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः 51। अतुलः शर्भो भीमः समयज्ञो हविर्हर्यः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् स्मितिञ्जयः 52। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः। महीधरो महाभागो वेगवान्मिताशनः 53। उद्भवः क्षोभो देवः श्रीगर्भः परमेश्वरः। कर्ण कारण कर्ता विकर्ता गहनो गुहा 54। व्यवसायो व्यवस्थानः संस्थानः स्थान्दो ध्रुवः। परर्ध्यः परम स्पष्टस्तुष्टः पुष्टः शुभेक्षणः 55। रामो विरामो विरजो मार्गो नेयो नयोनयः। वीरः शक्तिमता श्रेष्ठो धर्मो धर्मविदुत्तमः 56। वैकुंठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोक्षजः 57।
ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः 58 विस्तारः स्थावर स्थाणुः प्रमाण बीजम व्ययम् अर्थोनर्थो महाकोशो महाभोगो महाधनः 59 अनिर्विण्णः स्थविष्ठो भूर्धर्मयुपो महामखः नक्षत्रनिर्नक्षत्री क्षमः क्षामः समीहनः 60 यज्ञ इज्यो महे ज्येष्ठ क्रतुः 17 सतागतीयः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् 61 सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः 62 स्वापनः स्ववशो व्यापी नैकात्मा नैक कर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः 63 धर्मगुप्धर्मकृत धर्मी सत्सत्क्षर्मक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृत लक्षणः 64 गभस्तिनेमियः सत्वस्थः सिंहो भूत महेश्वरः आदिदेवो महादेवो देवेशो देवभृत गुरुः 65 उत्तरो गोप्तिर्गोप्ता ज्ञानगमः पुरात्नः शरीरभूत भृत भोक्ता कपीन्द्रो भूरिदक्षिणः 66 सोमपोमृतपः सोमः पुरुजित पुरुषोत्तमः विन्योजयः सत्यसंधो दाशार्हः सात्वता पतियः 67 जीवो विनीता साक्षी मुकुंदोमित विक्रमः अंभोनिधिरंतात्मा महोद्धिश्योन्तकः 68 अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनंदो नंदनो नंदः सत्यधर्मा त्रिविक्रमः 69 महर्षियः कपिलाचार्यः कृतज्ञो मेदिनीप्तियः त्रिप्तस्त्रिदशाध्यक्षो महाश्रृंगः कृतांतकृत 70 महाव्राहो गोविंदः सुषेणः कनकांगदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः 71 वेधाः स्वांगोजितः कृष्णो दृढ़ः संकर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महाम्नाः 72 भगवान भगानंदी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुगतिसत्तमः 73 सुधन्वा खंडपरशुरदारुणो द्रविणप्रदः दिविस्परिक सर्वदरिग व्यासो वाचस्पतिर्यो निजः 74 त्रिसामा सामगः साम निर्वाण भेषजम भिषक संन्यासकृच्छमः शांतो निष्ठा शांतियः परायणम 75 शुभांगः शांतिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोप्तिर्गोप्ता वृषभाक्षो वृषप्रियः 76 अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृत शिवः श्रीवत्सवक्षाः श्रीवासः श्रीप्तियः श्रीन्ता वरः 77 श्रीधः श्रीशः श्रीनिवासः श्रीनिधियः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः 78 स्वक्षः स्वंगः शतानंदो नंदिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः 79 उदीर्णः सर्वतश्चक्षुर्निशः शाश्वतस्थिरः भूषो भूषणो भूतिर्विशोकः शोकनाशनः 80 अर्चिष्मानर्चितः कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमित विक्रमः 81 कालनेमिनिहा वीरः शौर्यः शूर्जनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः 82 कामदेवः कामपालः कामी कांतः कृतागमः अनिर्देशव पुरविष्णुर्वीरोनन्तो धनंजयः 83 ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्मा ब्रह्म विवर्धनः ब्रह्मविद ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः 84 महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाविह 85 स्तव्यः स्तवप्रियः स्तोत्रं स्तुतियः स्तोता रणप्रियः पूर्णः पूर्यता पुण्यः पुण्यकीर्तिर्नामयः 86 मनोज्वस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुम्ना हविः 87 सद्गतियः सत्कृतियः सत्ता सद्भूतियः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः 88 भूतावासो वासुदेवः सर्वासुनिल्योनलः दर्पः दर्पदो दृप्तो दुर्धरोथापराजितः 89 विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेक मूर्तिरव्यक्तः शतमूर्तियः शताननः 90 एको नैकः सवः कह कि यत्तत् पद्मनुत्तमम् लोकबंधुर्लोकनाथो माधवो भक्तवत्सलः 91 सुवर्णवर्णो हेमांगो वरांगश्चंदनांगदी वीरहा विषमः शून्यो घृताशीर्चलश्चलः 92
अमानी मान्दो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधा धराधरः 93 तेजोवृषो द्युतिधरः सर्वशस्त्रभृता वरः प्रग्रहो निग्रहो व्यग्रो नैकशृंगो गदाग्रजः 94 चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् 95 समावर्तो निवृत्तात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा 96 शुभांगो लोकसारंगः सुतंतुस्तंतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः 97 उद्भवः सुंदरः सुंदो रत्ननाभः सुलोचनः अर्को वाजसनः श्रृंगी जयन्तः सर्वविजयी 98 सुवर्णबिंदुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः 99 कुमुदः कुंदरः कुंदः पर्जन्यः पावनोनिलः अमृताशोमृतवपुः सर्वज्ञः सर्वतोमुखः 100 सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरोश्वत्थश्चाणूरान्ध्रनिषूदनः 101 सहस्रार्च्यः सप्तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिरन्घोचिन्त्यो भयकृद्भयनाशनः 102 अनुर्बृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः 103 भारभृत कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः 104 धनुर्धरो धनुर्वेदो दंडो दमयता दमः अपराजितः सर्वस्हो नियंता नियमोयमः 105 सत्ववान सात्विकः सत्यः सत्यधर्मप्रायणः अभिप्रायः प्रियार्होरः प्रियकृत प्रीतिवर्धनः 106 विहायस्क्तिर्ज्योतियः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः 107 अनंतो हुतभुग् भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठान मद्भुतः 108 सनातनतमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिण 109 अरौद्रः कुंडली चक्री विक्रमयूर्जित शासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः 110 अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणा वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः 111 उत्तारणो दुष्कृतिः पुण्यो दुः स्वप्ननाशनः वीरः रक्षणः संतो जीवनः पर्यवस्थितः 112 अनंतरूपोऽनंत श्रीर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः 113 अनादिर्भूर्भुवो लक्ष्मीयः सुवीरो रुचिरांगदः जन्नो जनजन्मादिर्भीमो भीम पराक्रमः 114 आधारनिल्योधाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः 115 प्रमाण प्राणनिलयः प्राणभृत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः 116 भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञप्तिर्यज्वा यज्ञांगो यज्ञवाहनः 117 यज्ञभृद्यज्ञकृद्यि यज्ञभुग्यज्ञसाधनः यज्ञान्तकरिद्यज्ञगुह्यमन्नमन्नाद एव च 118 आत्मयोनिः स्वयंजातो वैखानः सामगायनः देवकीनंदनः स्रष्टा क्षितीशः पापनाशनः 119 शंखभृन्नंदकी चक्री शार्ंगधन्वा गदाधरः रथांगपाणिरक्षोभ्यः सर्वप्रहरणायुधः 120 सर्वप्रहरणायुध नम इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यानां शेषेण प्रकीर्तितम् 121 य इदं श्रेणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किंचित् सोमुत्रः च मानवः 122 वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजी भवेत् वैश्यो धन समृद्धः स्यात् शूद्रः सुखं वाप्नुयात् 123 धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम् 124 भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् 125 यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च
अचला श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् 126। न भयं क्वचिदाप्नोति वीर्य तेजश्च विन्दति भवत्यरोगो द्युतिमान बलरूप गुणान्वित 127। रोगार्तो मुच्यते रोगात् बद्धो मुचेत बंधनात् भयान्मुचेत भीतस्तु मुचेतापन्न आपदः 128। दुर्गाण्यति त्रत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्य भक्तिस्मन्वितः 129। वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्वपाप विशुद्धात्मा याति ब्रह्मा सनातन 130। न वासुदेव भक्तानां शुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधिभ्यः नैवोपजायते 131। इमं स्तवं धियानः श्रद्धा भक्तिस्मन्वितः युजेतात्मसुखशान्ति श्रीधितिस्मृति कीर्तिभ्यः 132। न क्रोधो न च मात्सर्य न लोभो नाशुभामतीः भवन्ति कृतपुण्याना भक्ताना पुरुषोत्तमे 133। द्यौः सचन्द्रार्क नक्षत्राखं दिशो भूर्मुहुद्धियः वासुदेवस्य वीर्येण विधृतानि महात्मनः 134। ससुरासुर गंधर्वन् सयक्षोर्गराक्षसम् जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् 135। इंद्रियाणि मनो बुद्धियः सत्त्वं तेजो बलं धृतियः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च 136। सर्वागमानामाचारः प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युतः 137। ऋष्यः पितरो देवा महाभूतानि धातवः जंगमा जंगमय चेदन जगन्नारायणोद्भवम् 138। योगो ज्ञान तथा सांख्यं विद्याः शिल्पादि कर्म च वेदाः शास्त्राणि विज्ञान में तत्सर्वं जनार्दनात् 139। एको विष्णुर्महद्भूतं पृथक भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्यः 140। इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् पठेद्य इच्छेत पुरुषः श्रेयः प्राप्तु सुखानि च 141। विश्वेश्वरमजं देवं जगतः प्रभवाप्ययम् भजन्ति ये पुष्कराक्षण न ते यान्ति पराभवम् 142।